ॐ नमः शिवाय साथश्रीकवस्तोत्रं श्रीगणेशाय नमः अस्य श्रीकवस्तोत्रं मन्त्रस्य ब्रह्मा ऋषि अनुष्टं छन्दः श्रीसदाशिवरुद्रो देवता ह्रीशक्तिं रकिलकं श्रीं ह्रीं क्लीं बीजं श्रीसदाशिवप्रीत्यर्थे शिवकवस्तोत्रं जपे विनियोगा अथ ध्या न्यासम् ॐ नमो भगवते ज्वलज्वालामालिने ॐ ह्रान् सर्वशक्तिधाम्ने ईशान्यात्मने अङ्गुष्ठांभ्या नमः ॐ नमो भगवते ज्वलज्वालामालिने ओम नारी ओ न री नितृप्ति तर्जने तर्जनिभ्या ओम नमो भगवते ज्वल ज्वर ज्वालानेु अदा धामने अघोरात्मने मध्यमाभ्या नम ओम नमो भगवते ज्वल ज्वालाने ॐ श्रीं रे स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनाभिकाभ्या नमः ॐ नमो भगवते ज्वरज्वालामालिने ॐ वां रौ अलुप्तशक्तिधाम्ने सद्योजात्मने कनिष्ठकाभ्या नमः ॐ नमो भगवते ज्वरज्वालामालिने ॐ यनादिशक्तिधाम्ने सर्वात्मने कर्तर्करपृष्ठां ध्या नमः एव उदयादि अथ ध्यानं वज्रदष्टत्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमृत्युङ्गं वन्दे शम्भुमुमापतिं अथापरं सर्वपुराणगुह्यं निशेषपापोहरं पवित्रं जयप्रद सर्वाविपत्त्वप्रोचमोचनं वक्ष्यामि शैव कवचहिताय ते वृषभुवाचि नमस्कृतं महादेवं विश्वव्यापिनीमीश्वरं वक्षे शिवमयं वर्म सर्वरक्षा कर शुचो देशे समासिनो यथावत्काल्पतसान् जितेन्द्रियो जितप्राणश्चिश्च योच्छिमं मम व्यये हत्कुण्डरीकान्तर्सन्निविष्टं स्फते च सा माध्यम अतीन्द्रियसुष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशं शिवरक्षामन्त्रं ध्यानावधूताखिलकर्मबन्धशीचरं चिदानन्दनिमग्नचेता षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कौचेन रक्षां मा पातु देवो हीरदेवतात्मा संसारकूपे पतितगम्भीरे तन्नामदिव्यं वरमन्त्रमूलं धुनोतो मे सर्वमघं हृदिस्थं सर्वत्र मारक्षत विश्वमूर्तिज्योतिर्मयानन्दं घनश्वीदात्मा मनोरनीयात् शक्तिरेखा स ईश्वर पातु भयादशेषात् यो भूस्पस्वरूपेण बिभर्ति विश्वपायात्स भूमे गिरिषोष्ठमूर्तिः यो पास्वरूतेन युना करोति सोवतु मा चलेभ्यं कल्पावसाने भुवनानि दग्धा सर्वाणि यो नृत्यति भूरलीला सकालरुद्रोवतो मादवाग्नित्यादि भीतेरखिलाच्च तापान् प्रदीप्तविद्युत्कनकावभासो विद्यावराभितिकुठारपाणि चतुर्मुखस्तपुरुषस्त्रिनेत्र प्राचासीत रक्षतु मामजस्रं कुठारवेदाङ्कुश पाशूलकपालढक्काक्षगुनाधनान् चतुर्मुखो नीलरुचिस्त्रिनेत्रं पायाद्घोरो दिशि दक्षिणस्यां कुन्दे दुशङ्ख स्फटिकावभासो वेदाक्षमालावभयाङ्क द्रक्षष्वतुवत्र सद्योधी जातो वधू मा प्रतीचां वराक्षमाला भयटङ्कहस्त सरोज किञ्जर्कसमानवर्ण त्रिलोचनश्वारुचतुर्मुघो मा पायादुलिचा दिशि वामदेवा वेदाभयष्टाङ्कपूषपाक्षटङ्कपालढक्काक्ष कशूलपानी शीतद्युतिपञ्चमुखो वतान् मीशान ऊर्ध्वं परं प्रकाशः मूर्धानमं व्यान्ममं चन्द्रमौलीभालं ममा व्यादथभालनेत्रः नेत्रे ममा व्याद्भकनेत्रहारी नासा सदा रक्षतु विश्वं नाथा पायाच्युति मे श्रुतिगीतकीर्ति कपोलमव्यात् सस्तता कपारी वक्र सदा रक्ष तो, वक्रो जिह्वा सदा रक्ष तो वेद जिह्वा कंठगिरीशोव नीलकंठा पानीदय पा पिनाकनी पानी। दुर्मूलमव्या धर्मबावक्ष स्थल दक्षकोवैं ममोदरम पाँ गिरी मध्यं ममा व्यानमन्धकारी हे रम्बतातो मम पातु नाभिपायात्कण्ठी धुर्ज धुर्जटीरीश्वरो मे उरुद्वयं पातु कुबेरमित्रो जानुद्वये मे जगदीश्वरारुव्यात केतूर केतुरव्यादत् पातु मम्मा पादहा, महेश्वरा पातु दीनदीया मे मा मध्यमामेव तु वामदेवा त्रिलोचना पातु तृतीयया मे वृक्षध्वजः पातु दीनान्त्ययामि पायान्निषादो शशिशेखरो मा गङ्गाधरो रक्षतु मा निशीथे गौरीपती पातु निशावसाने मृत्युञ्जयो रक्षितो सर्वकालकम् अन्तसीतहा रक्षतो शङ्करो मा सदा पातु बहिश्चित मामं तदन्तरे पातु पतिः सदा शिवो रक्षतु मा समन्तात् तिष्ठन्तमव्यादं भुवनेकनाथम् पायाद्वरतजन्त प्रमथादिनाथः वेदान्तवेद्योगतो मा निष्णन्त मामि पातु शिव शयानमः मार्गेषु मा रक्षतो नीलकण्ठ शैलदीदुर्गेषु पूरत्रयरी अरण्यवासादिमहाप्रवासे पायान् मृगव्याध उदारशक्तिः कल्पान्तकाटोपटुप्रकोटस्फुटाट् हासोच्छलिताण्डकोषः घोरारिसेनानवधूनिर्वारमहामया द्रक्षतु वीरभद्रा पत्येष्वमातङ्गघटावरुथसहस्रलक्षायुतकोटिभीषणम् अक्षोहिनीन्ना शतमाततीयान्ना छिन्नान्तु घोरकुठारधारया निहन्तु च्युप्रलयानलचर्च् विज्वेलत त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहर्वक्षरुका हिन्दी दीहिस्राश्रं सन्त्रासयत् विषधनु पिनाकः दुःस्वप्नदूषकुलदुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसनदुसंहादुर्यशांसि सद्ग्रहति व्याधिच्य नाशयतु मे जगतामरीशः नामावली ॐ नमो भगवते सदाशिवाय सकलतत्वकामाय सर्वमन्त्रस्वरूपाय सर्वयन्त्रधिष्ठाय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदुराय ब्रह्मरुद्रावतारिणी नीलकण्ठाय पार्वतीमनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मदुलितविग्रहाय महामनिमुपुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रहताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारेकनीलयाय तत्त्वादिताय गङ्गाधराय सर्वदेवादिदेवाय षडाश्रयाय सकलवेदान्तसाराय त्रिवर्गसाधनाय अनन्तकोटिब्रह्माण्डनायकाय अनन्तवासुकि तक्षकर्कोटकशङ्खकुलिक तक पद्ममहापद्म इति अष्टमहानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय काशद्विस्वरूपाय ग्रहणक्षत्रमादिने सकलाय कलङ्करिताय सकलौकैककर्त्रे सकल सकल सकलौकैकभर्त्रे सकलौकैकसंहत्रे सकलौकैकगुरवे सकलौकैकसाक्षिणे सकलनिं गुह्याय सकलवेदान्तपारगाय सकलौकैकवरप्रदाय सकलौकैकशङ्कराय शाश्वत शाश्वतनिजावसाय निराभासाय निरामयाय निर्मलाय निर्ब निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्कराय निरंकुशाय निष्कलंकाय निर्गुणाय निष्कामाय निरुप्लवाय निर्वन्ध्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निसङ्गाय निर्ध्वर्धाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्विधाय निष्क्रियाय निस्तुलाय निसंशयाय निरञ्जनाय निरूप रू, निरुप् निरुपविभवाय नित्यशुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जयजयरुद्रमहारौद्र भद्रावतारमहाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खणा खड् चर्म पाश शूल चाप बान, गदा शक्ति भिंदी पाल तोमर मुसल मुद्दर पाश मुद्दरपाश शतग्नी शतघ्निचक्रादि आयुष आयुधभीषकर सहस्रमुख द्रष्टाकरालवदन विकटाट्टहास नागेंद्र कुंडल नागेन्द्र हार नागेन्द्र वलय गजेन्द्र चर्मधर मृत्युंजय त्र्यंबक्रिपुरांत विश्वप विरूपाक्ष विश्वश्वर वृषभवाहन विष विभूषण विश्वमुख रक्षमा शक्तिमंत्र ज्वल ज्वल महामृत्यु अपमृत्युभय नाशय नाशय भय उत्साह उत्सादय सर्प भय शमय शमय चोरान मारे मारे मम शत्रु उच्चाटय उच्चा त्रिशूलेन विदारय बिदारय कुठारेन मिंदी मिंदी खड़गेन छिंद छिंद खटादेन विपोथय विपोथय मुसलन बाने निष्पेशय पाने सिंताड़य विषय विषय भीषय भूतानी अशेषूताय विद्रवय वेताल कृष्माण्डवेतालमारीच ब्रह्मराक्षसगनान् सन्त्रासय सन्त्रासय माम भय कुरु कुरु वित्रस्त मामम् अश्वासय अश्वासय माम उद्धर उद्धर संजीवय संजीवय श्रुतुण्डभ्या माम अप्यायय अप्यायय दुःखान्तुरे माम आनन्दय आनन्दय शिव कौचेन माम् अच्छादय अच्छादय सदाशु नमस्ते नमस्ते फलश्रुति वृषभौवाच इत्येतकवच शैव वरद व्याहन्तमया प्रशनम रहस्य सर्वदहीनां य सदाधारेन्मद्यशैव कवचमुक्तमं न तस्य जायते कापि भयं शम्भरोनुगृहात् चिनायु मृत्युर्वा महारोगः तोपि वा सद्य सुखवाप्तो दीर्घमायुष्यविन्दति सर्वदा रीघ्रशमनं सौमङ्गल्यविवर्धतं यो धत्तेकवचैव स दैव दैवैरपि पूज्यते महापातकसंघाते मूर्चते चोपपातके देहान्ते मुक्तिमाप्तोनि नि शिववर्मानुभावता त्वमपि श्रद्धया दन्त सद्या सद्यश्रेयो हव्याप्शंसि सुत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसुनवे दन्दो शम्खमः महाराम। खड़गचारिनीषूदन पुनश भस्मसम तदंगश गजाषटसहस्रिगुन से बल दधो भस्म प्राप्तबलेयुधुतिमति सराजपुत्र शुशुभेशरदर्क श्रििया तम प्राजलिभूँ स योगी नृपनंदनम एष खड्गो मया दत्तस् दत्तस्तपामन्त्रानुभावति दत्तस्त शीतधारमिमं खड्ग यस्मिन् दर्शयसे स्फुटं स सद्यो श्रीयते शत्रुं साक्षान् मृत्युरपि स्वयम् अस्य शङ्खस्य निहादयेषु नवन्ति तीता ते मूर्छिता पति शान्ति नस्य शस्त्राविचेतना विचेतना दिव्यौ परसैन्यविनाशिनो आत्मसैन्यपक्षान्ना शौर्यतेजो विवर्धनम् एतयोः प्रभावेन शैवेन कवचेन च द्विशतसहस्रनागान्ना बलेन महातापी च भस्मधारणसामर्थ्यानुच्छदृशेन विजेष्टसी प्राप्तसिंहासनं पितृं गुप्तासि पृथ्वीमी इति भद्रायुषं सम्यगनुशास्य समातृकं ताभ्यासपूजिता शोधयोगी स्वैरगर्तियो इति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचं समाप्तं श्रीसाम्बसदाशिवार्पणं नमस्तु